संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने पंचमी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में उसी के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं पंचमी विभक्तेः पुल्लिंग नपुंसकलिंग तथा आकारांत इकारांत स्त्रीलिंग रूपाणाम् अभ्यासं कृतवन्तः। इदानीं वयं पंचमी विभक्तेः इकारांत उकारांत ऋकारांत रूपाणाम् अभ्यासं कुर्मः। यथा हरिः प्रथमा, हरेः पंचमी, रविः प्रथमा, रवेः पंचमी, भानुः प्रथमा, भानोः पंचमी, गुरुः प्रथमा, गुरोः पंचमी, कार्यकर्ता प्रथमा, कार्यकर्तुः पंचमी, धेनुः प्रथमा, धेनोः पंचमी। वयम् एतेषां रूपाणाम् अभ्यासं कुर्मः। हरेः हरिभ्यां हरिभ्यः, कवेः कविभ्यां कविभ्यः इति पुल्लिंगे, धृतेः धृतिभ्यां धृतिभ्यः, ख्यातेः ख्यातिभ्यां ख्यातिभ्यः इति स्त्रीलिंगे, भानोः भानुभ्यां भानुभ्यः, गुरोः गुरुभ्यां गुरुभ्यः इति पुल्लिंगे, धेनोः धेनुभ्यां धेनुभ्यः इति स्त्रीलिंगे, पितुः पितृभ्यां पितृभ्यः, भ्रातुः भ्रातृभ्यां भ्रातृभ्यः इति पुल्लिंगे, मातुः मातृभ्यां मातृभ्यः इति स्त्रीलिंगे। इदानीम् अहं शब्दं वदामि, भवन्तः रूपाणि वदन्तु। रवि, रविभ्यां रविभ्यः, मुनि, मुनेः मुनिभ्यां मुनिभ्यः, कवि, कवेः कविभ्यां कविभ्यः, कपि, कपेः कविभ्यां कविभ्यः, ऋषि, ऋषेः ऋषिभ्यां ऋषिभ्यः। तथैव स्त्रीलिंग शब्दानाम् अभ्यासं कुर्मः। ख्याति, ख्यातेः ख्यातिभ्यां ख्यातिभ्यः, सुमति, सुमतेः सुमतिभ्यां सुमतिभ्यः, स्वाति, स्वातेः स्वातिभ्यां स्वातिभ्यः, रुचि, रुचेः रुचिभ्यां रुचिभ्यः, विपणि, विपणेः विपणिभ्यां विपणिभ्यः। उत्तमम्। भानोः, अहं शब्दं वदामि, गुरु, गुरोः गुरुभ्यां गुरुभ्यः, प्रभु, प्रभोः प्रभुभ्यां प्रभुभ्यः, विष्णु, विष्णोः विष्णुभ्यां विष्णुभ्यः, शंभु, शम्भोः शम्भुभ्यां शम्भुभ्यः, जन्तु, जन्तोः जन्तुभ्यां जन्तुभ्यः, पशु, पशोः पशुभ्यां पशुभ्यः, रिपु, रिपोः रिपुभ्यां रिपुभ्यः, तरु, तयोः तरुभ्यां तरुभ्यः, तन्तु, तन्तोः तन्तुभ्यां तन्तुभ्यः, रज्जु, रज्जोः रज्जुभ्यां रज्जुभ्यः, पितुः, अहम् एकं शब्दं वदामि, नेता, नेतृभ्यां नेतृभ्यः,
कार्यकर्ता कार्यकर्तुः कार्यकर्तृभ्यां कार्यकर्तृभ्यः भ्राता भ्रातुः भ्रातृभ्यां भ्रातृभ्यः दाता दातुः दातृभ्यां दातृभ्यः वक्ता वक्तुः वक्तृभ्यां वक्तृभ्यः माता मातुः मातृभ्यां मातृभ्यः याता यातुः यातृभ्यां यातृभ्यः स्वसा स्वसुः स्वसुभ्यां स्वसुभ्यः एतानि इकारांत उकारांत ऋकारांत शब्दानां पंचमी विभक्ति रूपाणि सन्ति। अब आप जान गए होंगे कि इकारत और उकारत शब्दों के पंचमी विभक्ति एक वचन रूप हरे है, गिरे है, विश्राम हो, शंभो हो ऐसे होते हैं। ऋकारत शब्दों के पंचमी विभक्ति एक वचन रूप तो मातुः पितुः ऐसे होते हैं। इदानीं पंचमी विभक्ति प्रयोगः कुत्र कुत्र भवति इति पठामः। विभागे सति अवधिभूतस्य पंचमी विभक्तिः भवति। यथा वृक्षात् फलं पतति। वृक्षः अस्ति, फलम् अस्ति। फलं वृक्षे संयुक्तम् आसीत्, पतितम्, अतः वृक्षात् फलस्य वियोगः अभवत्। वृक्षः अवधिभूतः अस्ति, अतः वृक्ष शब्दस्य पंचमी विभक्ति भवति। आशिषः ग्रामात् आगच्छति। आशिषः ग्रामात् यदा आगच्छति तदा आशिषस्य ग्रामात् वियोगः भवति, अतः ग्राम शब्दस्य पंचमी विभक्ति भवति। यदा वियोगः भवति तदा पंचमी विभक्तिः भवति। इदानीं कुत्र कुत्र वियोगः भवति इति भवन्तः वाक्यानि वदन्तु। भवान् वदतु। भ्राता विदेशात् भारत आगच्छति। विदेशात् भारतम् आगच्छति। पुनः वदतु। भ्राता विदेशात् भारतम् आगच्छति। उत्तमम्। अहं विपणेः आगच्छामि। समीचीनम्। राधाकृष्णः मथुरायाः वृन्दावनं गच्छति। पात्रात् जलं स्रवति। अहं समुद्रात् रत्नानि आनयामि। अहम् अमेरिकायाः आगतवान्। सैनिकः अश्वात् पतति। भवान् वदतु। मुखात् दन्तः पतति। वानरः वृक्षात् वृक्षं प्लवते। अहम् आपणात् फलम् आनयामि। मम मित्रं विदेशात् आगच्छति। छात्राः विद्यापीठात् गृहं गच्छन्ति। अहं ग्रामात् आगच्छामि। प्रधानमन्त्री विदेशात् आगच्छति। ग्रामात् फलम् आनयामि। समीचीनम्। पंचमी विभक्तेः अन्यम् एकं सन्दर्भं पश्यामः। पथिकः व्याघ्रात् बिभेति। पथिकः कस्मात् बिभेति? व्याघ्रात् बिभेति। यस्मात् भयं भवति तस्य पंचमी विभक्तिः भवति। पथिकः व्याघ्रात् बिभेति। शिशुः तैलपात् बिभेति। उद्दण्डः बालकः शिक्षिकायाः बिभेति। व्याघ्रात् बिभेति। तैलपात् बिभेति। शिक्षिकायाः बिभेति। यस्मात् भयं भवति
तस्य पंचमी विभक्तिः भवति। वयम् उदाहरणानि पश्यामः, अभ्यासं च कुर्मः। मुषकः बिडालः बिभेति। बिडालः एतस्य पंचमी विभक्ति रूपं कृत्वा वयं वदामः। मुषकः बिडालात् बिभेति। वदन्तु। बिडालः कुक्कुरः। वदन्तु। हरिणः व्याघ्रः। पर्वतः वज्रः। सज्जनः दुर्जनः। यस्मात् भयं भवति अथवा भयं न भवति तस्य पंचमी विभक्तिः भवति। भक्तः हरेः न बिभेति। शूरः रिपुः। वदन्तु। नारदः विष्णुः। शिष्यः गुरुः। धृतिः सुमतिः। बिभेति इस क्रियापद का प्रयोग किया गया तो जिससे भय होता है उसकी पंचमी विभक्ति होती है। इदानीं कः कस्मात् बिभेति इति भवन्तः वाक्यानि वदन्तु। भवान् वदतु। शिशुः मार्जालात् बिभेति। धेनुः व्याघ्रात् बिभेति। धेनुः व्याघ्रात् बिभेति। पुनः वदतु। धेनुः व्याघ्रात् बिभेति। रावणः रामात् बिभेति। सिंहात् बिभेति। कुक्कुटः व्याघ्रात् बिभेति। पुत्रः पितोः बिभेति। पुत्रः पितुः बिभेति। पुत्रः पितुः बिभेति। जनः पापात् बिभेति। सर्पः नकुलात् बिभेति। भवान् वदतु। अहं चोरात् बिभेमि। व्याघ्रः गजात् न बिभेति। अहं भ्रातुः बिभेमि। हरिणः व्याघ्रात् बिभेति। व्याघ्रः धेनोः न बिभेति। सिंहः हरिण्याः न बिभेति। अहं पत्न्याः बिभेमि। नेता पत्रकारात् बिभेति। इदानीं पंचमी विभक्तेः अन्यम् एकं सन्दर्भं पठामः। माता शैत्यात् शिशुं रक्षति। आरक्षकः चोरात् धनं रक्षति। देवः कष्टात् भक्तं रक्षति। रक्षति इति प्रयोगं कुर्मः तदा यस्मात् रक्षणं भवति तस्य पंचमी विभक्तिः भवति। यथा कष्टात् चोरात् शैत्यात् इति वयं दृष्टवन्तः। इदानीम् एतस्य उदाहरणेन सह अभ्यासं कुर्मः। माता शैत्यात् शिशुं रक्षति।
माता शैत्यात् शिशुं रक्षति। आरक्षकः चोरात् धनं रक्षति। देवः कष्टात् भक्तं रक्षति। एकवारं भवन्तः वदन्तु। प्रथमम् अहं वदामि। माता शैत्यात् शिशुं रक्षति। वदन्तु। आरक्षकः चोरात् धनं रक्षति। देवः कष्टात् भक्तं रक्षति। रक्षति इति प्रयोगं यदा कुर्मः तदा यस्मात् रक्षणं भवति तस्य पंचमी विभक्तिः भवति। यथा शैत्यात् रक्षति। कस्मात् रक्षति? उत्तमम्। आरक्षकः चोरात् धनं रक्षति। आरक्षकः कस्मात् धनं रक्षति? देवः कष्टात् भक्तं रक्षति। देवः कस्मात् रक्षति? कष्टात् रक्षति। अतः शैत्यात् चोरात् कष्टात् इति पंचमी विभक्ति रूपाणि सन्ति। वयं तादृशानां रूपाणाम् उदाहरणसहितम् अभ्यासं कुर्मः। गुरुः अज्ञानं शिष्यः। गुरुः अज्ञानात् शिष्यं रक्षति। वदन्तु। विष्णुः मकरः गजः। महिला मार्जारी दुग्धम्। देवः दुर्जनाः सज्जनाः। आरक्षकः लुण्ठकाः जनाः। रामः राक्षसाः यज्ञम्। कृष्णः कष्टानि पाण्डवाः। पिता जन्तवः पुत्रः। कृषकः कपयः फलानि। इदानीं कः कस्मात् रक्षति इति भवन्तः वदन्तु। भवान् वदतु। सैनिकः चोरात् धनं रक्षति। उत्तमम्। राजा वैरिभ्यः प्रजाः रक्षति। अहम् अग्नेः पुस्तकं रक्षामि। राजा कष्टात् जनान् रक्षति। अहं व्याघ्रात् धेनुं रक्षामि। कृषकः बालकेभ्यः फलानि रक्षति। माता शिशुम् आतपात् रक्षति। दिलीपः सिंहात् नन्दिनीं रक्षति। भवान् वदतु। सैनिकाः शत्रुभ्यः देशं रक्षन्ति। शिक्षकः जलात् पुस्तकं रक्षति। समीचीनम्। अन्यभाषायाः संस्कृतं रक्षामि।
देवाः दैत्येभ्यः स्वर्गं रक्षन्ति। अहं शिशुं जलात् रक्षामि। अहं मूषिकात् रोटिकां रक्षामि। अहं तैलपात् तैलं रक्षामि। दन्तवेन कीटेभ्यः दन्तान् रक्षति। इदानीं वयम् एतत् सन्दर्भे एकं श्लोकं शृणुमः। तैलाद्रक्ष जलाद्रक्ष रक्ष मां श्लथबन्धनात् आकुभ्यः परहस्तेभ्यः एवं वदति पुस्तकम् एवं वदति पुस्तकम्। तैलाद्रक्ष जलाद्रक्ष रक्ष मां श्लथबन्धनात् आकुभ्यः परहस्तेभ्यः एवं वदति पुस्तकम् एवं वदति पुस्तकम्। पश्यन्तु, रक्षति इति प्रयोगे अत्र पंचमी विभक्ति प्रयोगः बहुवारं कृतः अस्ति। यथा तैलात् रक्ष, जलात् रक्ष, श्लथबन्धनात् रक्ष, आखुभ्यः रक्ष, परहस्तेभ्यः रक्ष इति किं वदति? इति पुस्तकं वदति। जब कोई किसी की रक्षा करता है तो जिससे रक्षा होती है उस शब्द की पंचमी विभक्ति होती है। वयम् एकं सुभाषितं शृणुमः। वरं एको गुणी पुत्रः न च मूर्खशतान्यपि एकश्चन्द्रः तमोहन्ति न च तारागणोऽपि च न च तारागणोऽपि च। वरं एको गुणी पुत्रः न च मूर्खशतान्यपि एकश्चन्द्रस्तमोहन्ति न च तारागणोऽपि च न च तारागणः अपि च। एतस्य सुभाषितस्य अर्थः अस्ति मातापित्रोः अधिकाः पुत्राः भवन्ति चेत् आनन्दः भवति एव। अष्टपुत्रवती भव इति ज्येष्ठाः आशीर्वादान् वदन्ति किल, किन्तु सर्वे अपि पुत्राः मूर्खाः सन्ति चेत् को वा लाभः? मूर्खपुत्राणाम् अपेक्षया एकः एव गुणवान् पुत्रः अस्ति चेत् वरम्। सुभाषितकारः अत्र एकेन उदाहरणेन एतत् निरूपयति। गगने अनेकानि नक्षत्राणि सन्ति, किन्तु तेन तमसः अपसारणं न भवति एव। एकः एव चन्द्रः समग्रम् अन्धकारं नाशयति। तथैव एकः एव श्रेष्ठः पुत्रः कुलं तारयति, मूर्खपुत्राः न। सुभाषित का अर्थ, एक ही योग्य पुत्र हो तो वह 100 मूर्ख पुत्र से श्रेष्ठ है। जिस प्रकार सैकड़ों तारागण भी अंधकार का नाश नहीं कर सकते, किंतु एक ही चंद्रमा अंधकार के नाश के लिए पर्याप्त होता है। धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद। Thank you.